ओम अस्य श्री हनुमत्सहस्रनाम स्तोत्रमन्त्रस्य श्रीरामचन्द्रऋषिः अनुष्टुप्-छन्दः श्रीमन्महारुद्रो देवता। ह्रीं श्रीं ह्रौं हां बीजं श्रीं इति शक्तिः किल किल बुबुबु कारणे इति कीलकं लङ्काविध्वंसनेति कवचं मम सर्वकारसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं शुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं गोष्पदीकृतवाराशिं पूज्यमस्तकमीश्वरं ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितं वामहस्तसमाकृष्ट दशास्याननमण्डलम् उद्यदिक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। अथ स्तोत्रम्। हनुमान् श्रीप्रदो वायु पुत्रो रुद्रो नयोजरः मृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः शर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिः विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरोरविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो विनेचरः बालो वृद्धो युवा तत्त्वगम्यः सखायजः अञ्जनासुनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवः स्वर्महर्लोको जनलोकः तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मः प्रतिष्ठाता रामेष्टः फल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णसत्यः पीतवासा दिवाकर समप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षग्नो रामदूतश्च शाकिनी जीविताहरः बुभुकारहतारार्तिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्श्रितो हरिः शीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छो मितप्रभः ब्रह्मपुच्छः परब्रह्म पुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नाश्च सदाशिवः सन्मतिः सद्गतिः भुक्तिः मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः उदधीक्रमणो देवः संसारभयनाशनः वालिबन्धनकृतद्विश्व जेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केश गृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रीभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रसादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभुक्ताथ मारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगो लाङ्गुलीमाली लाङ्गुलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशोमितरोमाथ रामभक्तविधायकः ध्यायाधेयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षक पूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्यरार्तिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्यायी ऋषिकेशो विष्णुभक्तो जटीबली देवारिदर्पहा होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः
निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्य तपः साध्यो महेश्वरः जानकी घनशोकोत्थ तापहर्ता पराशरः वाङ्मय सद्रूपः कारणं प्रकृतिपरः भाग्यदो निर्मलो नेता पुच्छलङ्का विदाहकः पुच्छबद्धो यातुधान रिपुप्रियः छायापहारी भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुरभास्वान् यमो निरृतिदेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुर्केतुर्मरुद्दाता धाता हर्ता समीरजः मशकी कृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा सुधा हविकव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उड्डीन् गतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तरः विपाप्मा निष्कलङ्कोऽथ महान् मदहङ्कृतिः खं वायुः पृथ्वी चापो वह्निर्दिक्काल एकलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्यमयः पुराणश्च खेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उत्कीतो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् शर्वरीपतिः किल्किलारवसन्त्रस्त भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्नादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्दशाः बृहद्दनुर्बृहत्पादो बृहन्मूर्धा बृहत्सुनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंशयः उत्तराराशास्थितः शीशो दिव्यौषधिवशः खगः शाखामृगः कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथ्वीपतिः अपराजितो जितारातिः सदानन्ददः ईशिता गोपालो गोपतिर्योद्धा कलिस्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षाश्च मायानिर्मितपिष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखी सुखप्रदो नागो महेशकृत्संस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसोरसज्ञः सन्मानो रूपं चक्षुः श्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिङ्कारमानगः नेति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासः कविरङ्गिराः भृगुवशिष्ठश्च वनो नारदस्तुम्बरूहरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमातन्त्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथी नित्यः सम्पूर्णकामश्च भक्तकामधूबुत्तमः गणपः केशवो भ्राता
पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात् कामजितः कामदहनः कामः काम्यफलप्रदः मुद्रोपहारी रक्षोघ्नः क्षितिभारहरो बलः नखद्रष्टा युधो विष्णु भक्तो भक्ता भयप्रदः दर्पः दर्पतो द्रष्टा शतमूर्तिर्मूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा तदन्नाभः कृतागमः अम्भोधिलङ्घनः सिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुः मुकुन्दो भूरि दक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तऋषिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमात्रेनिवेशितः सप्तलोकैकमुकुटः सप्तहोत्रः स्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंशयः सप्तछन्दोनिधिः सप्तः छन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोक हारिदौर्भाग्यनाशनः सर्ववश्यकरो गर्भ दोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथ महेश्वरः मेखली कवची खड्गी भ्राजिष्णुर्जिष्णुसारथिः बहुयोजनविस्तीर्णः पुच्छपुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहशातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्योस्तुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्च भृष्टदोनिष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थिधन्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कुर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामश्रयो हरिः नन्दिभृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारीतरक्षश्च नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकी तक्षकः तथा सुवर्णवर्णो बलाढ्यश्च कुरुजेताघनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावः तारार्ति गर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भुक्ता नानाचेष्टोत्थचञ्चलः स्वस्थस्तव स्वास्थः दुःशातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघ नादः संहृतराक्षसः क्षरोक्षरोन्विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः श्रुतिकण्ठश्च सहायः सहनायकः अस्थूलस्तवनणोर्भर्गो देवसंस्कृतिनाशनः अध्यात्मविद्यासारश्च अपि अध्यात्मकुशलस्तुतिः अकल्मषः सत्यहेतुः सत्यदेह सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा
ऋष्वनासो वृकोदरः लम्बोष्ठः कुण्डलीचित्र माली योगविदाम्बरः विपश्चित कविरानन्द विग्रहो नल्पनाशनः फाल्गुनी सुनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः आकारादिक्षराकान्त वर्णनिर्मितविग्रहः उलूखलमुखः सिद्धः सन्तुष्टः परमेश्वरः सृष्टजङ्घः श्लिष्टजानुः शिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुर्वोचिष्णुः कृषिष्णुः स्थाणुरेव च हरिरुद्रानुकृद्वीक्ष कम्पनो भूमिकम्पनः गुणप्रभा सूत्रात्मा वीतरागः स्तुतिप्रियः नागकन्या भयध्वंसी कृतपुण्यः कपालभृत् अनुकूलोक्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्रक्ष प्रभुदृढः अष्टाङ्गयोगफलभुः सत्यसन्धः पुरुष्टुतः श्मशानस्थानिलयः प्रेतविद्रावणक्षमः पंचाक्षरपरः पंचम मातृको रञ्जनोध्वजः योगिनीवृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धप्रमोद आनन्दः सत्यजीवपतिर्धरः नवद्वारपुराधारः प्रत्यग्रहसामगायनः षट्चक्रधामा सर्वलोक भयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिर्धरो नेता विरूपः स्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियः सुतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः संद्विहिनिः शर्तु शर्व ईश्वरः फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पंचविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवस्ते भीमः सर्वदुष्टनिबर्हणः ऊर्जः स्वामी जलस्वामी शूली माली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभांगश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षः रक्षो भूतप्रभञ्जनः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्णवती मन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभुरुग्रश्च कामधुः सदागतिर्मातरिश्वा रामपादाब्जुषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवंस्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीराम पादसेवाधुरन्धरः इदं नाम सहस्रं तु चोदिते प्रत्यहं नरः दुःखो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरं वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयं त्रिकालपठनादस्य सिद्धिः स्यात्करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः एहि कामुष्मिकांसोऽपि लभते नात्र संशयः संग्रामे सन्निविष्टानां वैरिविद्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयेद्वा समाहितः सर्वान् कामान् वाप्नोति वायुपुत्रप्रसादतः इति श्री हनुमान सहस्रनाम स्तोत्रम